नमस्कारम् पैन्दवद् दशकम् कपिलगीतै शान्त्रानन्दरागम् मतिरिह गुणशक्ता बन्धकृत्ते स्वशक्ता त्वमृतकृतुपरुन्ते भक्तियोगस्तशक्तिम् महदनगमलव्य भक्तिरेवात्रसाध्या कपिलत्तनुरृतित्वं देवहोध्यैन्यगादिः प्रकृतिमहत् अहङ्कारा च मात्रा च भूतानि अपि हृतपि दशाची पुरुष पञ्चविंशः इति विदितविभागो वीदा मुच्यते स प्रकृत्या कपिलत्तनुरृदित्वम् देवहूद्यैन्यगादिः प्रकृतिगतगुणौ गैर्नाजते पुरुषोऽयम् यदि तु सचति तस्य तत् गुणास्तं भजेरन् मदनुभजनतत्त्वालोचनै साप्यपेयत् कपिलत्तनुदि त्वं देवहोध्यैन्यगादिः आसनाध्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुताङ्गं रुचितुलिततमालं शीलये तानुवेलं कपिलत्तनुदित्वं देवहोध्यैन्यगादिः मम गुणगणलीला कर्णनै कीर्तनाद्ये महीसुर सरि दोघ प्रक्य चित्तानवृद्धे भवति परम भक्तिस साहि मृद्योर्विचेत्री कपिल तनुरwidetildeव देवोद्यज्ञक देहे अहः बहुलहिंसा सञ्चित्तार्थैकुटुम्बम् प्रदिनमनुपुष्णन् स्त्रीजितो बाललाली विशदिहि गृहसक्तो यातनामय्य भक्तः कपिलत्तनुदि त्वम् देवहो यवति जडरग्न जातबोदोप्य कांटे प्रसवकलितबोद पीटयउल्लंकेबाल्यम पुनरपिपदमुखेत पी एवतरुण्यकाले पितृसुरगणयाजी धार्मिको योगृहस्थ स च निपततिकाले दचिनात्वोपहामि मयि निहितत्मकामं कर्मदूदपदार्थं कपिलत्तनुदि त्वं इति सुविदितवेद्याम् देवहे देवहूतिं। क्रुधनुदिमनुगृह्य त्वम् गतो योगिसङ्गैः विमलमदिरदासो भक्तियोकेन मुक्ता त्वमपि च न हितार्दम् वर्धसे प्रागुती च परम किमु बहूध्य त्वत्पदाम्बोजभक्तिम् सकलभयविनेत्री सर्वकामोपनेत्री वदसि खलु त्वं तत्विदूया तत्विदूयामयान्मे गुरपवनपुरे स त्वय्युपादत्स्वभक्तिम् गुरपवनपुरे स त्वय्योपातत्सभतिम् ॐ श्रीहरये नमः श्रीगुरुवायुरप्पासरणम्